व्यक्तित्व परिचयः मनोहर परिक्करः पञ्चपञ्चाशत्यधिक नवदशशततमे वर्षे डिसेम्बर् मासस्य त्रयोदशदिनाङ्के गोवाप्रदेशस्य मापुसाक्षेत्रे जातः अयं भारतस्य रक्षामन्त्री तथा च गोवाप्रदेशस्य मुख्यमन्त्री आसीत्। तस्य पितुः नाम गोपालकृष्णपरिकरः तदा च मातुः नाम राधाबाई परिकरः आसीत्। सः मराठी माध्यमेन स्वप्रारम्भिकीं शिक्षां प्राप्तवान्। बाल्यकालात् एव सः मेधावी आसीत्। सः बाल्यकाले एव राष्ट्रियस्वयंसेवकसङ्घस्य सदस्यः अभवत् तथा च सक्रियरूपेण कार्यमपि करोति स्म। स्व अद्वितीयप्रतिभायाः कारणात् सः IIT मुम्बई महाविद्यालये प्रवेशं प्राप्तवान्। सः ततः स्नातकशिक्षां प्राप्तवान्। शिक्षायाः अनन्तरं सः राष्ट्रियस्वयंसेवकसङ्घस्य सक्रियकार्यकर्ता अभवत्। कालान्तरे सः भाजपादलस्य सदस्यः भूत्वा राजनीतिक्षेत्रे प्रविष्टवान्। चतुर्नवत्यधिकनवदशशततमे वर्षे सः पणजीतः विधानसभायाः निर्वाचने विजयं प्राप्तवान्, किन्तु भाजपा बहुमतं न प्राप्तवती। एतदर्थं सः विपक्षस्य भूमिका निर्व्यूढवान्। 2000 वर्षे सः विधानसभा निर्वाचने विजयं प्राप्तवान् तथा गोवाप्रदेशस्य मुख्यमन्त्री अभवत्। तस्मात् कारणात् एव भाजपा प्रथमवारं गोवाप्रदेशे सर्वकारस्य निर्माणं कृतवती। 2014 वर्षे यदा सः भाजपा लोकसभा निर्वाचने विजयी अभवत् तदा परिकरः भारतस्य रक्षामन्त्री अभवत्। 2017 वर्षे भाजपादलं गोवाप्रदेशे पुनः विजयं प्राप्तवान्। तदा गोवाप्रदेशस्य जनाः इच्छन्ति स्म यत् परिकरः एव तेषां मुख्यमन्त्री भवेत्। एतदर्थं सः रक्षामन्त्रीपदं त्यक्त्वा पुनः गोवाप्रदेशस्य मुख्यमन्त्री अभवत्। किञ्चित् समयानन्तरं सः कर्करोगेण पीडितः जातः, तथापि सः कार्यरतः आसीत्। 2019 वर्षे मार्च 17 सः दिवङ्गतः। तस्य कठोरपरिश्रमकारणतः अपारसफलताकारणतः सः बहून् पुरस्कारान् प्राप्तवान्। धन्यवादः।